अस्यां संस्कृत ईपीजी पाठशालायां भवतां भवतीनां च स्वागतम्। अहं डॉक्टर शीतलाप्रसाद शुक्लः श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे पुराणेतिहास विभागे साहाचार्यः। अद्य वयं मध्यकालीन भारतम् इति विषये अध्ययनं करिष्यामः। सामन्तवादस्योदयः, सिन्धुपराभवः, राष्ट्रकूटगुर्जरपालानां संघर्षः, राजपुत्रकालः, सल्तनतकालः, गुलामवंशः, सय्यदवंशः, लोदीवंशः, बहमनी विजयनगरराज्ये भक्ति आन्दोलनं, मुगलसाम्राज्यं, मराठाशक्ति उद्भवः एते विषयाः अस्मिन् पाठे प्रस्तोष्यन्ते। सामन्तवादस्योदयः मौर्य उत्तरकालाद् एव सामन्तशासकानां प्रभावशालिनीम् उपस्थितिः दृश्यते। शक-कुषाणादि शासकैः पराजितराजानः समूलः न नाशिताः, अपितु अधीनस्थनरेशरूपेण उपकृताः। गुप्तकाले ग्रहणमोक्षनीत्या अपि एष एव परिणामः आसीत्। वर्धनकाले वेतनस्य स्थाने भूम्यधिकाराः प्रदत्ताः। एवमेव पूर्वमध्यकाले सामन्तशासकानाम् उल्लेखनीया संख्यावलोक्यते। सामन्तवादस्य उद्भवे पतनशीलव्यापाराद् उत्पन्ना आर्थिकव्यवस्था अपि प्रमुखकारणरूपेण विवेचिता। अष्टमशताब्द्यां यदा केन्द्रीयसत्ता निर्बला जाता, तदा अधीनस्थसामन्ताः शक्तिसञ्चयं कृत्वा स्वतन्त्राः अभवन्। एवमेव देशः सङ्कुचितदृष्टिसम्पन्नेषु अनेकलघुराज्येषु विभक्तः, येषु दूरदृष्टेः अभावः आसीत्। आसन्नवैदेशिक आक्रमणं काले अपि तानि परस्परं संघर्षरतानि अभवन्। सिन्धुपराभवः भारतस्य समृद्धे चर्चा अरबदेशे व्यापारिभिः सम्प्राप्ता। तया प्रेरितः अरबशासकः 37 ईस्वी वर्षे थानास्थाने 44 ईस्वी वर्षे सिन्धे च आक्रमणम् अकरोत्, परन्तु साफल्यं न प्राप्तवान्। अन्ततः तत्र इस्लां शक्तयः सुस्थापिते धनलोलुपः अरबशासकः अल-हज्जान् स्वजामातारं मुहम्मद बिन कासिमम् इति सेनापतिं सिन्धजयाय प्रयस्यत्। तदाक्रमणस्य तात्कालिकं कारणं सिन्धुतटे अरबशासकस्य जलयानस्य लुण्ठनं कथ्यते। तात्कालीनः सिन्धशासकः दाहिरा प्रजासु अलोकप्रियः, क्षीणसाधनः, सैन्यदृष्ट्या दुर्बलः आसीत्। तथापि सः वीरतया शत्रुसैन्यस्य सामुख्यम् अकरोत्। कासिमः एकस्य देशद्रोहिणः सहायतया प्रथमतः देवलनगरं जितवान्, ततः क्रूरतया तत्र हत्याकाण्डं कारितवान्। तदनन्तरं सः नीरुनगरम् अधिकृतवान्। ब्राह्मणवादे 22 ईस्वी वर्षे तस्य दाहिरेण सह युद्धम् अभवत्। दौर्भाग्यत् राजा आहता, ससम्भ्रान्ता सेना पराजिता। दाहिरा युद्धभूमौ मारितः। तस्य राज्ञी जौहरं कृतवती। ततः अरबसेनापति अरोरनगरं, तत्पश्चात् मुल्तान् नगरं जितवान्, लुण्ठितवान्। यः मुल्तान् पराजयोऽपि देशद्रोही एव कारणं, यः गुप्तजलापूर्तिविषये सेनापतये उक्तवान्। 15 ईस्वी वर्षे अरबदेशे सत्तापरिवर्तनं कारणात् कासिमः प्रत्यावर्तितः, यातनासहितः मारितश्च। यद्यपि राजनीतिकदृष्ट्या अस्या घटनाया विशदो प्रभावो नाभवत्, यतः शेषभारते सुदृढराज्यानाम् उपस्थितिः आसीत्। ललितादित्य मुक्तापीडेन तु अरबसेना विजिता अपि, तथापि सांस्कृतिक-धार्मिक-क्षेत्रेषु दूरगामिनः प्रभावाः अभवन्। ज्योतिष, गणित, आयुर्वेद
चित्रकला वास्तुकलादीनां ज्ञानम् अरबदेशः भारतात् प्राप्तवान्। अनेक भारतीय ग्रन्थाः अरबी भाषायाम् अनुदिताः, परन्तु सिंध प्रदेशात् हिंदू धर्मः प्रायशः समाप्तः, अतः अग्रिमा क्रमणकारिभिः सदैव तत्रतः सहयोगः प्राप्तः। राष्ट्रकूट गुर्जर पालानां संघर्षः। अष्टम शताब्द्याम् अन्तिम चरणे पाल गुर्जर प्रतिहार राष्ट्रकूटाः प्रमुखशक्तयः आसन्। उत्तरभारते गुर्जर प्रतिहाराणां पूर्वे पालानां, दक्षिणे राष्ट्रकूटानां प्रभुत्वमासीत्। प्रथमतः राष्ट्रकूट नरेशः ध्रुवः विरोधिनौ जितवन्तौ, परन्तु तस्य मृत्योः पश्चात् राष्ट्रकूटः दक्षिणेयो संकुचितः। पालवंशस्य धर्मपालः हिमालयविन्ध्योर्मध्ये पूर्वपश्चिम सागरपर्यन्तं राज्यं स्थापितवान्, परन्तु तस्य पुत्रः नागभट्टः राष्ट्रकूटैः पराजितः। देवपालस्य पश्चात् पालसाम्राज्यम् अस्तङ्गतम्। गुर्जर प्रतिहाराणां चरमोत्कर्षः मिहिरभोजस्य काले अभवत्। सः कला साहित्य धर्माणां संरक्षकरूपेणापि स्मर्यते। तदनु महेन्द्रपालस्य राज्यं गिरिद्वयपर्यन्तं पूर्वापर समुद्रपर्यन्तं च विस्तृतं। राजशेखरः तस्यैव सभायाम् आसीत्। अन्ततः गढ़वाल शासकेन यशपालं विजित्य गुर्जर प्रतिहार वंशस्य सत्ता समाप्ता। राजपुत्रकालः। राजपुत्राणाम् उत्पत्तिः अग्निकुण्डात् मन्यते। प्रथमतः दाहिरस्य सहायतायै उपस्थितानां 5,000 राजपुत्राणाम् उल्लेखः प्राप्यते। परम्परानुसारेण राजपुत्राणां 36 कुलानि मन्यन्ते। प्रमुख राजपुत्र राजवंशानां सूची अधोलिखिता। चन्देलवंशः, परमारवंशः, चौलुक्यवंशः, सोलंकी राजपुत्रः, चौहानवंशः, गुहिलवंशः, गाढ़वालवंशः, चन्देल शासकै, खजुराहो मंदिराणि निर्मापितानि। अस्य वंशस्य यशोवर्मा दुर्जय कालिंजर दुर्ग कारितवान्। तस्य पुत्रः छंग वीरः विजेता चासीत्। सः महमूद सुल्तानस्य आक्रमणानि रोद्धुं सफलोऽभूत्। 280 उत्तर 11 ईस्वी वर्षे चन्देल राजा परमार्ददेवः पृथ्वीराजेन विजितः। तस्य कालस्य आल्हा ऊदल वीरद्वयस्य गाथा महोबा क्षेत्रे प्रचलिताः। 63 उत्तर 1100 वर्षे अलाउद्दीन खिलजी नृपेण अस्याधिकांशं राज्यम् अधिकृतं। परमारनरेशः मुञ्जः कलाप्रियः विद्वान् कुशल सेनानायकश्चासीत्। सः चालुक्यः परेशं तैलपं वारं जितवान्, परन्तु स्वाकृत मूर्खतया बन्दीकृतः। मारितश्च तस्य भ्राता सिन्धुराजः तत्प्रतिशोधं कृतवान्। सिन्धुराजस्य पुत्रः भोजः संस्कृतसाहित्ये प्रसिद्ध यो स महान् सरस्वती सेवक आसीत्। अन्ततः 5 उत्तर 13 ईस्वी वर्षे वंशस्य अन्तिमः शासकः महलकदेवः खिलजी नृपेण जितः। 40 उत्तर 900 ईस्वी वर्षे चौलुक्यनरेशः मूलराजः सारस्वत मंडल प्रदेशं स्थापितवान्। तस्य जीवनं युद्धेष्वेव व्यतीतं। तस्य वंशे जयसिंहः विस्तृतं राज्यं स्थापितवान्। तस्य सभायां जैन विद्वान् हेमचंद्र आसीत्। अन्तो गत्वा अयं वंशोऽपि खिलजी नृपेण कीर्ति नष्टः। चाहान वंशस्य नैकाः शाखा शाकंभरी चाहनेषु पृथ्वीराज तृतीयः मुहम्मद गौरीं पराजितवान्, परन्तु द्वितीये युद्धे सः तेनैव विजितः। गुहिलवंशे बप्पा रावल इति प्रसिद्धनरेशः यः अरब सैन्यं जितवान्। खिलजी वंशस्य काले रत्नसिंहः सिंहासनारूढः आसीत्। गुहिलवंशस्य एका शाखा सिसोदिया विख्याता। कानिकुब्जे चंद्रदेवेन गढ़वाल सत्ता स्थापिता।
तस्य पुत्रः गोविन्दचन्द्रः अनेकयुद्धानां विजेता आसीत्। तदनु विजयचन्द्रः तत्पश्चात् जयचन्द्रः कान्यकुब्ज सिंहासनम् आरूढवान्। जयचन्द्रः पृथ्वीराज तृतीयस्य समकालिकः आसीत्। एते राजपुत्राः वीराः युद्धप्रियाः स्वाभिमानिनः आसन्। पारस्परिक संगठनाभावे एकैकशः तुर्क आक्रमणकारीभिः विजितः राजपुत्राणां वैफल्यस्य कारणानि राजनैतिक विखण्डीकरणं, लघुराज्येषु समन्वयाभावः, संगठनाभावः, अकुशलरणनीतिः, तुर्कसैन्यस्य धार्मिकोत्साहश्च आसन्। राजपुत्रराज्यानि पारस्परिकसङ्घर्षे यो निरता अभवन्। अत्र ध्यातव्यमस्ति यद्यपि राजपुत्रः तुर्काक्रमणकाले वैफल्यताम् अधिगतवन्तः, तथापि मुगलकाले अपि ते महत्त्वपूर्णसैनिकशक्तिरूपेण उत्तरभारते प्रतिष्ठिता। महमूद गजनवी यदा महमूद गजनवी 1000 ईस्वी वर्षे भारतम् आक्रमत तदा भारते पूर्वोक्त राजपुत्रराज्यैः सह पाञ्चालस्य हिन्दूशाही काश्मीरराज्यं, बङ्गप्रदेशे पालवंशः, कानिकुब्जे प्रतिहारवंशः, गुर्जरप्रदेशे चालुक्यपरमारौ, दक्षिणे चोल चालुक्य राजानौ च अवर्तन्त। ते परस्परं कटुसंघर्षे निरताः आसन्। प्रजा असन्तुष्टा च अवर्तत। गजनवी धर्मप्रचाराय किं वा धनलोलुपतैव आक्रमणम् अकरोत्। प्रथमतः सीमान्तनगराणि अध्यकरोत्। ततः अग्रिमे वर्षे पाञ्चालनृपं जयपालं जितवान्। सः भेरानगरं, सुल्तानं, थानेश्वरं, लवपुरं, मध्यदेशं, कालिञ्जरं, सिन्धं च विजितवान्। काश्मीरं जेतुं सः समर्थो नाभवत्। ग्वालियर्दुर्गमपि तस्य हस्ते न पतितम्। 8 ईस्वी वर्षे आनन्दपालः हस्तिद्रोहेण विजितः। 25 ईस्वी वर्षे सः सोमनाथमन्दिरं लुण्ठितवान्। सः 17 वारं भारते आक्रमणं कृत्वा मन्दिराणि व्यनाशयत्, नगराणि निर्धनान्यकरोत्, अतुलां सम्पत्तिं गजनीदेशं नीतवान्। सः सैनिकः साहसी, धैर्यवान्, बर्बरः, क्रूरः, निर्दयः, लुण्ठकः च आसीत्। मुहम्मद गौरी गुलाम वंशश्च। यदा गोरदेशस्य शासकः मुहम्मद गौरी भारतम् आक्रमत तदा पश्चिमोत्तरप्रदेशे गजनी शासकाधिपत्यं, सिन्धप्रदेशे उमर शासनं, मुल्ताने शिया सम्प्रदायस्य कर्मानी शासनम्, उत्तरभारते पञ्चसशक्त राजपुत्रराज्यानि आसन्। दिल्ली अजमेर क्षेत्रे चाहणः पृथ्वीराज तृतीयः, कानिकुब्जे गढ़वालवंशीयः, जयचन्द्रः, गुर्जरदेशे सोलंकी, चालुक्यः, मूलराजः, बिहारप्रदेशे पालवंशः, बङ्गे सेनवंशः शासनं कुर्वन्ति स्म। मुहम्मद गौरी मुल्तानम्, उच्छदेशं, पुरुषपुरं, लवपुरं, श्यालकोटं च विजित्य मूलराजेन च पराजितः पृथ्वीराजेन सह तराइन स्थाने भीषणयुद्धम् अकरोत्। पराजितः आहतः गौरी कथमपि प्राणान् संरक्ष्य गजनीदेशं प्राप्तवान्। अग्रिमे वर्षे यो सः पुनः सैन्यसङ्गठनं कृत्वा तराइन क्षेत्रे आगतः। तस्य छलेन कूटनीत्या च पृथ्वीराजः पराजितः, निगृहीतः, अजमेरं नीत्वा घातितश्च। अप्रतिमः योद्धा पृथ्वीराजः जयचन्द्रेण अन्यैः राजपुत्रैश्च सह युद्धे यो स्वशक्तिं नाशितवान्। सः अधिको उदारतायाः स्वभोगविलासस्य च मूल्यं प्रायच्छत्। तदनु गौरी कानिकुब्जम् अध्यक्रामत्। जयचन्द्रः वीरतया युद्धम् अकरोत्, परन्तु दौर्भाग्यात् बाणप्रहारं प्राप्तवान्, निहतवान् च। पराजितः गौरी
भाग्येन जितः। ततः सा ग्वालियरं तस्य सेनापतिः कुतुबुद्दीन ऐबकः, कालिंजर परः सेनापतिः बख्तियार खिलजी बिहारं वंग च जितवन्तः। पांचाले विद्रोहशमनाय गच्छन् गोरी खोखरः जातीयेन मारितः। तदनुत्तरभारते कुतुबुद्दीन ऐबक निर्पेण गुलामवंशः स्थापितः। यतो हि सः तस्य उत्तराधिकारिणः च क्रीतदासः प्रायशः आसन्। गुलामवंशे कुतुबुद्दीन ऐबकः इल्तुतमिशः तस्य पुत्री रजिया सुल्ताना बलबनः च प्रमुखः शासकः अभवन्। इल्तुतमिशः बलबनः च क्रूरतायाः पराकाष्ठां प्राप्तवन्तौ। अस्य वंशस्य शासकानां समयः विद्रोहाणां शान्तौ राजसभायाः षड्यन्त्रोन्मूलने यो गतः। 10 शासकेषु 7 अन्यशासकैः कुलीनैः वा घातिताः। हिन्दूशासकाः कृषकाः धनिकाश्च कराघातेन पीडिताः। बलवन्निर्पेण मंगोल आक्रमणं शान्तं क्रूरतया मेवाती लुण्ठकानां समस्या निराकृता। सशक्त गुलाम समूहः तिरस्कृतः। 90 उत्तर 19शततमे ईस्वी वर्षे जलालुद्दीन खिलजी वंशं स्थापितवान्। तस्य वंशे अलाउद्दीनः अतिक्रूरः शासकः अभवत्। यः जलालुद्दीन छलेन निहत्य राज्यसिंहासनं प्राप्तवान्। तदनु रणथम्भौरम् आक्रान्तवान्। देवगिरी मालवा मंदावरञ्च विजितवान्। मारवाड़ जालौर चित्तौडञ्च लुण्ठितवान्। चित्तौडराज्ञी पद्मिनी अन्य महिलाभिः सह जौहरं कृतवती। सा दक्षिणभारते अपि आक्रमणं कृत्वा देवगिरी वारंगल द्वारसमुद्रं मधुराज्य जितवान्। तस्य समये अनेक हिंदू मंदिराणि ध्वस्तानि, पुस्तकालयाश्च ज्वालिताः। हिन्दूजनाः प्रपीडिताः। तस्य सेनापतिना मल्लिका काकूरेण विश्वासघातेन सह समूलः नष्टः। 20 उत्तर 13शततमे ईस्वी वर्षे गयासुद्दीन तुगलकः दिल्लीपतिर्भवत्। सा वारंगल उत्कल वंग तिरहुत चाधिकृतवान्। तुगलकाबादनगरम् अनेक भवनानि चाकारयत्। तस्य पुत्रः मुहम्मद बिन तुगलक नाम्ना राज्यम् अकरोत्। सा सुसंस्कृतः विद्वान् दूरदर्शी परन्तु क्षिप्रकारी आसीत्। तस्य दिल्लीतः देवगिरिं राजधानी परिवर्तनं, ताम्रमुद्रा प्रचालनं, खुरासान कराजल विजय योजन इतिहासज्ञैः सम्यक् आलोचिता। क्षिप्रकारित्वेन अन्यकारणैश्च तस्य सर्वाः योजनाः भ्रष्टाः। तस्य समये 12 अधिकविद्रोहाः अभवन्। तदनु फिरोज तुगलकः निर्माणप्रियः, उत्पीडकः, धर्मान्धः, दयालुः, अकुशल शासकश्च आसीत्। तदनु तुगलक वंशस्य काले यो तैमूर आक्रमणं सञ्जातं। तेन धर्मान्धेन क्रूरेण बर्बरेण लक्षाधिकाः हिन्दूजनाः मारिताः। मन्दिराणि नाशितानि, जनाः लुण्ठिताः, पीडिताः च। दिल्लीनगरे तेनायोजितं त्रिदिवसीयहत्याकाण्डं प्राचलत्। भारतस्य नगराणि विलुण्ठ्य व्यवस्थां विनाशय सा स्वदेशं समरकन्दं गतवान्। तैमूरस्य प्रतिनिधि खिज्र खां दिल्लीम् आगत्य सैयद वंशं स्थापयत्। तद्वंशे मुबारक शाह, मुहम्मद शाह, अलाउद्दीनः, आलम शाहश्च शासकाः अभवन्। तत्समये विद्रोहिणां प्रभावः प्रावर्धत। आलम शाहस्य मन्त्री हमीद खां बहलोल लोदी दिल्ली शासनाय निमन्त्रितवान्। तेन लोदी वंशः स्थापितः। अस्मिन् वंशे बहलोल, सिकंदर, इब्राहिम इति 3 शासकाः अभवन्। सिकंदरः अफगान नरेशान् दलयत्। धौलपुरं ग्वालियरञ्च अध्यकरोत्।
तस्य पुत्रः इब्राहिमा मेवाणम् आक्रमत्। राणाशांगा वीरेण च पराजितः। तस्य काले इस्लाम खां इत्यस्य दमने भीषणं रक्तपातं संजातं। तेन भीतः पाञ्चालाधिपतिः दौलतः खां काबुल शासकं बाबरं दिल्ल्याम् आक्रमणाय निमन्त्रयत्। तेन सह पानीपतयुद्धे इब्राहिमा पराजितः मारितश्च। षड् उत्तर द्वादशशत ईस्वीतः षड्विंशति उत्तर पञ्चादशशत ईस्वी पर्यन्तं दिल्ली शासनं सल्तनत कालः इति रूपेण विख्यातम्। साम्राज्यस्य विशालता, निरङ्कुश शासनं, धनिकानां षड्यन्त्रः, प्रजानाम् असन्तोषः, धार्मिक सहिष्णुता, सैन्यबलस्य प्रामुख्यं, केन्द्रीयशक्तेः दुर्बलता अस्य साम्राज्यस्य अन्त्यम् अकरोत्। अस्य कालस्य केचित् शासकाः यद्यपि कुशलप्रशासकाः, वीराः, सैन्यबलपरिपूर्णाः च आसन्, परन्तु तेषु उदारतायाः अभावो दृश्यते। यदि काचित् उदारता प्रदर्शिता अपि सा बहुसंख्यकहिन्दुप्रजानां कृते शशृङ्गसदृश एव। तस्मादेव प्रजायाः सहयोगाभावे कस्यापि शासनं चिरस्थायी नाभवत्। बहमनी विजयनगरराज्ये बहमनी राज्यं मुहम्मद तुगलकस्य शासनस्य अन्तिमचरणे इस्माइल नामकः धनिकः दौलताबादं स्वतन्त्रराज्यम् उद्घोषितवान्। सः हसन नामक वीरं नृपम् अकरोत्। तेनैव बहमनी राज्यं स्थापितं। गुलबर्ग नगरं तस्य राजधानी च कृता। तेन तद् राज्यं गुलबर्ग, दौलताबाद, बरार, बीदर इति चतुर्षु प्रान्तेषु विभक्तं। तस्य पुत्रः मुहम्मद शाह हिन्दुमन्दिराणां विनाशकः, धर्मविद्वेषी चासीत्। सप्तसप्तति उत्तर द्वादशशत ईस्वी वर्षे शान्तिप्रियः मुहम्मद शाह द्वितीयः सिंहासनम् आरूढवान्, परन्तु तस्य मृत्योः पश्चात् 25 वर्षपर्यन्तं विलासी फिरोज शाह राज्यम् अकरोत्। सः त्रिवारं विजयनगरेण युद्धं कृतवान्। तस्य पुत्रः अहमद शाह निर्दयः आक्रान्तः आसीत्। तदनु अलाउद्दीन द्वितीयः, हुमायूं, निजाम शाह, मुहम्मद शाह तृतीयः शासकाः अभवन्। अन्तिमशासकस्य कलीमुल्ला शाहस्य मृत्योः पश्चात् बहमनी राजस्थाने पञ्चराज्यानि उदितानि। वरारस्य इमाम शाही, बीजापुरस्य आदिल शाही, अहमदनगरस्य निजाम शाही, गोलकुण्डायाः कुतुब शाही, बीदरस्य वरीद शाही। बहमनी राज्ये अमीराः, धनिकाः, विलासिनः चासन्। ग्रामीणानां दशा शोचनीया अवर्तत इति यथनेशियं नाम 70 उत्तर 1400 वर्षे आगतः यात्री अलिखत। विजयनगरराज्यं विजयनगरराज्यस्य स्थापना हरिहरबुक्का भ्रातृभ्यां 37 उत्तर 1300 ईस्वी वर्षे तुङ्गभद्रानद्याः तटे कृता। हरिहरेण 47 उत्तर 1300 ईस्वी वर्षपर्यन्तं, तदनु बुक्का नृपेण 79 उत्तर 1300 ईस्वी पर्यन्तं राज्यं कृतं। तस्य पुत्रः हरिहर द्वितीयः दानी, शान्तप्रियः, प्रतापी च आसीत्। विजयनगरराज्यस्य शासनं सुविभक्तं। न्यायव्यवस्था कठोरा, करः न्यूनः, सैन्यव्यवस्था सुगठिता, सामाजिक दशा श्रेष्ठा, आर्थिक दशा संपन्ना च आसीत्। कालीकट विख्यात समुद्रपत्तनम् आसीत्। वैदेशिक व्यापारः तथैव समुद्री व्यापारः सुसंपन्नः आसीत्। तेलुगु, तमिल, कन्नड़ साहित्यस्य प्रगतिः संजाता। वास्तुकला, संगीतकला, नृत्यकला चापि उन्नतः। विठ्ठल स्वामी मन्दिरं स्थापत्यकलाया उत्कृष्ट उदाहरणं। सायणेन सुप्रसिद्धानि वेदभाष्यानि अस्मिन्नेव काले लिखितानि। 102 वर्षपर्यन्तं सुसम्पन्नं विजयनगरराज्यं बहमनीराज्यानां युद्धैः, अयोग्योत्तरसैनिकसङ्घटनैः, प्रान्तपतीनां प्रबलतया, पश्चिमतटस्थपुर्तगालनिवासिनां
स्वार्थै पतनकाले अत्याचार शासकै अस्तंगतम। भक्ति आंदोलनम। प्राचीन कालादेव ज्ञानकर्म भक्त्याः मोक्षमार्गरूपेण स्वीक्रियन्ते। उपनिषत्सु गीतायां महाभारते च भक्तिमार्गस्य उल्लेखः प्राप्यते। संतलत्काले कबीर रामानुजाचार्य रामानंद निम्बकाचार्य मध्वाचार्य वल्लभाचार्य चैतन्य महाप्रभु सूफी साधु भी भक्तिधाराया प्रवाहिता। तस्या उद्भव कारणे विद्वत्सु मतभेदा दृश्यन्ते। केचित् विद्वांसः इस्लाम धर्म प्रसारस्य प्रतिक्रियारूपेण, केचित् तत्कालीन सामाजिक आर्थिक परिस्थितीनां कारणेन उद्भूतं, केचित् नैराश्यभावात्पन्नम् इदम् आन्दोलनं मन्यते। वस्तुतः सर्वेषां कथने काश्चित् सत्यांशो वर्तते। तत्कालीन हिंदू समाजः अत्याचारिभिः धर्मविद्वेषिभिः शासकैः आक्रान्तः आसीत्। संगठनाभावे तान् निराकर्तुं कोऽपि भारतीयराजा सक्षमो नासीत्। ईदृशे काले तेषां ध्यानं आन्तरिकदोषान् प्रति प्रत्यावर्तितं। एवमेव सामाजिकसुधारस्य मूलभावनया सुसम्पन्नम् इदम् आन्दोलनं शीघ्रमेव सकले देशे लोकप्रियत्वम् अधिगतम्। रामानुजाचार्य वैष्णवधर्मोपासकः विशिष्टाद्वैतवादं प्रचारयत्। सा सगुणोपासनाया समर्थक आसीत्। रामानन्दः प्रत्येकं जातीनां सज्जनान् स्वशिष्यरूपेण स्वीकृतवान्। तेषु शिष्येषु कबीरः, रैदासः, सेनः सुविख्यातः। कबीरस्य समाजस्य रूढौ प्रहरणं तीक्ष्णतरमासीत्। निम्बार्काचार्यः कृष्णभक्त विभिन्नसम्प्रदायेषु समन्वयस्य प्रयत्नम् अकरोत्। मध्वाचार्यः युवावस्थायां सन्यासं गृहीत्वा भक्तिमार्गं प्रसारयत्। कृष्णभक्तः वल्लभाचार्यः शुद्धाद्वैतवादं स्थापयत्। चैतन्य महाप्रभु बंगदेशनिवासी स्थाने भ्रमित्वा गुरुसेवायाः कृष्णभक्तेश्च समर्थनं कृतवान्। मुस्लिं प्रचारकाणां सूफीवादः अपि वेदान्तेन प्रभावितः दृश्यते। भक्ति आन्दोलनस्य प्रमुखतत्त्वानि निम्नलिखितानि। मोक्षप्राप्ते भक्तिमार्गस्य प्रचारः, सामाजिक-धार्मिक-कुरीतीनां विरोधः, धर्ममार्गे सरलता, सामाजिक समन्वय भावना, ईश्वरविश्वासः। तत्कालीन शासकेषु अविश्वासः। इदम् आन्दोलनं सल्तनतस्य पतने संजाते अपि मुगल कालपर्यन्तं गतवत्। नानक, सूर, मीरा, तुलसी आदयः अस्य परम्परां संवर्धयत्। अनेनैव सिद्ध्यते अस्योद्भवस्य निहितकारणानि केवलं राजनैतिकानि एव नासन्। मुगल साम्राज्यं षड्विंशति उत्तर पंचदशशततमे ईस्वी वर्षे काबुल शासकः बाबरः इब्राहिम लोदी नृपं पानीपतियुद्धे पराजितं कृत्वा दिल्लीम् अध्यकरोत्। तदनु खानवा इति स्थाने राणासाङ्गानां राजपुत्रवीरं विजित्य मुगलशासनं स्थिरम् अकरोत्। सा बाबरनामा इति ग्रन्थे स्वजीवनगाथाम् अलिखत्। 63 उत्तर 1500 ईस्वी वर्षे सा मृत्युं प्राप्तवान्। तदनु हुमायूं दिल्ली सिंहासनम् आरूढवान्। हुमायूं पदस्य अर्थः भाग्यवान् भवति, परन्तु सा जीवने दौर्भाग्यमेव असहयत्। 39 उत्तर 1500 वर्षे बक्सर युद्धे पुनश्च 40 उत्तर 1500 वर्षे सा कान्यकुब्जे शेरशाहेन पराजिता। ततः 10 वर्षाणि सा थार रेगिस्ताने इतस्ततः अभ्रमत्। 55 उत्तर 1500 ईस्वी वर्षे ईरान साम्राज्य सहायताया सा पुनः दिल्लीं प्राप्तवान्, परन्तु तस्य अग्रिमे एव वर्षे सा दिवङ्गतः। शेरशाह सूरी अफगान भूस्वामी शेर खां बहार खान नृपस्य पुत्रस्य संरक्षकत्वेन स्वप्रभावम् अवर्धयत्। ततः 37 उत्तर 1920 वर्षे बंगस्य बृहद् भूभागम् अध्यकरोत्। बक्सर युद्धे मुगल सैन्यं विजित्य सा स्वराज्यम् असहमता
कान्यकुब्जपर्यन्तम् अकरोत्। अग्रिमे वर्षे कान्यकुब्जे मुगलशासकं जित्वा सा उत्तरभारते सूरीसाम्राज्यम् स्थापयत्। सा 5 वर्षाणि राज्यम् अकरोत्। 45 उत्तर-15शततमे ईस्वी वर्षे कालिञ्जर् दुर्गमाक्रमत्। तत्रैकेन विस्फोटेन सा मृत्युं प्राप्ता। तस्य 5 वर्षाणां स्वल्पशासनकालः तस्य प्रशासकीयकार्याणां कृते स्मर्यते। तस्य प्रमुखकार्याणि त्रिधातुमिश्रिताया मुद्राया प्रचालनं, ग्रैण्ड ट्रैङ्क रोड इति मार्गस्य निर्माणं, भूसुधारः, सैन्यसङ्घटनस्य सुदृढीकरणं। सः न्यायी, वीरः, साहसी, चतुरः च शासकः आसीत्। मुगलवंशस्य महत्तमः शासकः अकबरः आसीत्। तस्य बाल्यकालः रीवाराज्ये राजपुत्रैः सह व्यतीतो अभवत्। पितुः मृत्योरन्तरं सः राज्याभिषिक्तः राजपुत्रः मुगलशासकानां शत्रवः आसन्। तान् सः विविधोपायैः स्वप्रभावे आनीतवान्। केचित् वैवाहिकसम्बन्धैः, केचित् राज्यलाभैः, केचित् आक्रमणैः मुगलानां राज्यव्यवस्थायां समामेलिताः। केवलं मेवाड़राजः महाराणा प्रतापः पराधीनतां न स्वीकृतवान्। हल्दीघाटी युद्धे पराजिते अपि सा जीवनपर्यन्तं सङ्घर्षम् अकरोत्। अकबरेण जजिया नामकः कुख्यातकरः समाप्तः। प्रायशः प्रजास्तरे हिन्दुभ्यः अधिकारः प्रदत्तः। शिया सुन्नी सम्प्रदायोः मध्ये अपि समन्वयस्य प्रयासं कृतवान्। तस्य उदारवादिदृष्टिकोणेन उलेमावर्ग आकृष्टश्च विस्तृतसाम्राज्यं स्थापित्वा तेन जनकल्याणकार्याणि कृतानि। स्वसभायां हिन्दुजनेभ्यः कानिचित् उच्चपदानि स्वीकृतानि। राज्ये धर्माचरणाय स्वातन्त्र्यं प्रदत्तवान्। तस्यान्तःपुरेऽपि राज्ञः स्वधर्मपालनाय स्वतन्त्रः अवर्तन्त। परन्तु इतिहासज्ञैः तस्य उदारता साम्राज्यविस्तारस्य उपकरणरूपेण दृष्टा। यत्रेयं नीतिर्न सफला, सक्रूरतया शत्रुराज्यं नाशितवान्। दुर्गावत्याः राज्यं तथैव मेवाड़राज्यमपि अस्य उदाहरणं। सा बुद्धिमान्, विजेता, कुशलप्रशासकः, दूरदर्शी, समन्वयकः शासक च आसीत्। अनेन समन्वयवादिदृष्टिः एव तेन दीन ए इलाही धर्मः प्रचालितः। अन्ये सा 5 उत्तर-1600 ईस्वी वर्षे दिवङ्गतः। तदनु तत्पुत्रः जहांगीर ततः शाहजहां दिल्ली सिंहासनम् अशोभयत्। एतयोः काले वास्तुकलायाः, भवननिर्माणकलायाः, चित्रकलायाः विशिष्टोन्नतिर्दृश्यते। आगरा नगरस्य ताजमहल इति विश्वप्रसिद्धभवनं शाहजहां द्वारा निर्मापितं मन्यते। तस्य पुत्रः औरङ्गजेबः स्वभ्रातृभिः प्राणान्तकम् उत्तराधिकारयुद्धम् अकरोत्। युवराजं दाराशिकोहं दिल्लीनगरे बर्बरतया निहत्य सा शासनं प्राप्तवान्। स्वपितरं निगृह्य तं कारागारे अक्षिपत्। उत्तराधिकारयुद्धे तेन हिन्दुसामन्तानामपि सहयोगः प्राप्तः। सा धार्मिकदृष्ट्या उदारः आसीत्। शासनस्य 22तमे वर्षे पुनः जजिया हिन्दुसामन्तानामपि सहयोगः प्राप्तः। सा धार्मिकदृष्ट्या अनुदारः आसीत्। शासनस्य 22तमे वर्षे पुनः जजिया नामकं धार्मिकं कर्म प्रारब्धवान्। मुस्लिम परम्परावादीनां समर्थनाय च हिन्दुप्रजाः उत्पीडयत्, मन्दिराणां विध्वंस कारयत्। इस्लाम धर्मः तेन कठोरतया पालितः। नैरोज पर्वं प्रतिबन्धितं। सङ्गीतनृत्यानि सभायां निषिद्धानि। शिया सम्प्रदायस्य मुहर्रम पर्व अपि प्रतिबन्धितम्। आर्थिकसंसाधनानि सम्पूरितुं तेन प्रजासु, विशेषतः हिन्दुप्रजासु बहुविधाः अत्याचाराः कृताः। एतैः कारणैः तस्य काले विद्रोहाणां संख्या प्रवृद्धा। महाराष्ट्रे शिवराजवीरस्य नेतृत्वे सफलमराठाविद्रोहः अभवत्। शिवाजी स्वतन्त्रराज्यस्य स्थापनाम् अकरोत्। तस्य पुत्रः शम्भुजी मुगलशासकेन प्राणदण्डेन दण्डितः। प्रत्युत्तरे मराठाशक्तिः मुगलसत्ताविनाशाय कृतसङ्कल्पा अभवत्। आगरा दिल्ली क्षेत्रे जाटविद्रोहः
अफगान विद्रोह सिख विद्रोह च तस्यैव काले अभवन् राजपुत्रैः अपि दुर्गादासं नेतृत्वे उत्तराधिकारणात् विद्रोहः कृतः। तस्याधिकांशसमयः विद्रोह दमनस्यैव गतः तथापि सा विद्रोहशमनं कर्तुं पूर्णरूपेण क्षमा नाभवत्। अमीरजनैः मुगलशासकः काष्ठपुत्तलिकः कृता राजभवने हत्याकाण्डानि अभवन्। पिता पुत्रैः भ्राता भ्रातृभ्यश्च मारितः। शाह आलम नृपस्य शासनकाले अहमद शाह अब्दाली आक्रमणम् अकरोत्। मुहम्मद शाह रङ्गीला इत्यस्य काले धर्मान्धस्य क्रूरः नादिर शाह फारस निवासी आक्रमणम् अकरोत्। भारतस्य नगराणि बहुशः विलुण्ठे सा यत्र तत्र रक्तपातम् अकरोत्। अनेन सर्वेण मुगलशक्तिः विनष्टा। अन्तिमशासकस्य बहादुर शाहस्य शासनं रक्तदुर्गपर्यन्तं सीमितमासीत्। सा 1750 ईस्वी वर्षस्य प्रथम भारतीय स्वतन्त्रतासङ्ग्रामे प्रतिभागम् अकरोत्। एवं रूपेण अयं पाठः। धन्यवादः।